धर्मगुप्धर्म धर्मगुप्धर्मकृद्धर्मे सदसक्षरमक्षरम् अविज्ञाता सहस्रांशर्विधातकृतलक्ष्मणः गवस्तनेमि सत्त्वस्त सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूता भृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोम पुरुजित्पुरुषत्तमः विनयोजय सत्यसन्धो दासर्हा सत्वतां पतिः जीवो विनीता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिसयोऽन्तकः अजो माहः स्वभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्द सत्य धर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिदस्यादक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दो सुषेण कनकाङ्गदी गुह्यो गहीरो गहनो गुप्तचक्रगदाधरः वेदस्वाङ्गो जितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षो पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमालेहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वकण्डपरशुर्दारुणो द्रविणप्रदः दिवि सर्वदृग्वासो वाचस्पतिरयोनिजः त्रिसामासामगासाम निर्वाणं भेषजं बिषक् सन्न्यासकृच्छ्रमः शान्तो निष्ठा शान्तिपरायणं सुगङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः हनिवर्ति निवृतात्मा संक्षेप्ता श्रीमकृच्छिवः श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमतां वरः श्रीधः श्रीस श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेय श्रीमां लोकत्रयाश्रयः स्वक्षस्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः उदीर्ण सर्वतश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अच्छिष्मनच्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोऽमितविक्रमः कालनेमि निहावीर शौरी सूरजिनीश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीर्योऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महारगः महाक्रतुर्महायश्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियस्तोत्रं स्तुतिस्तोत्तारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतवासो वासुदेव सर्वासो निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति सताननः एको नैकस्तव किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमशून्यो घृतशीरच्छलच्छलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमुदो सुमेधमेधजो धन्य सत्यं मेधधराधरः तेजो वृषो द्युतिधर सर्वशस्त्रुभृताम्बरः प्रगृहो निगृहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावत्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभङ्गो लोकसारङ्ग सुतन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरो सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी
सुवर्णबिन्दुरक्षभ्य सर्ववागीश्वरेश्वरः महाहृदो महावर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दो पर्जन्यः पावनोऽनिलः अमृतासु मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजित् शत्रुतापनः व्यग्रोदोदुम्बरो सतश्चाणुरान्द्रनिषूदनः सहस्रार्चे सप्तजिह्वैः सप्तैधः सप्तवाहनः अमूर्तरनगोचिन्तो भयकृद्भयनाशनः अनिर्बृहत्कृतस्थूलो गुणबुन्निर्गुणो महान् अधृतस्वधृतश्वासः प्राङ्वांसो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वसहो नियन्तो नियमो यमः सत्त्ववान् सात्विक सत्य सत्यधर्मपरायणः अभिप्रायः प्रयारोहः प्रयकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्भूतभुग्विभुः रविर्विरोचनः सूर्यो सवितारविलोचनः अनन्तो हृद्भुग्भुक्ता सकदो नैकजोऽग्रजः अनिर्विण्णा सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रौ कुण्डले चक्रे विक्रम योषितशासनः सप्तातिगशब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणावरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरास्रो गभीरात्मा विदुषो व्याधिसो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पदाचार प्राणद प्रणवः पणः प्रमाणं प्राणनिलय प्राणवृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातकः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दन स्रष्टाक्षिति सः पापनाशनः सिंहबृन्नन्दकी चक्रे साङ्गधन्वगदाधरः रदाङ्गपाणिरक्षभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाले गदि सङ्गी सङ्के चक्रीश नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवाभिरक्षतु वनमाले गदि सङ्गी सङ्के चक्रीश नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवाभिरक्षतु वनमाले गदि सङ्गी सङ्गी चक्रीश नन्दकी श्रीमन्नारायण विष्णुर्वासुदेवाभिरक्षतु श्रीवासुदेवाभिरक्षतु ॐ नम इति